नाय च सुरथाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुधिने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्धुर्याय च हनन्याय च नमो विष्णवे च प्रमिषाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वक्याय च नमो वेद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वैख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो दिक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रकरणाय चोत्तरणाय च नमस्तीत्याय च कुल्याय च नमः सक्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः केदुंसिलाय च क्षयणाय च नमः कपदिने च पुलस्तये च नमः इहिन्याय च प्रपद्याय च नमो विजयाय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो हितल्याय च निवेक्प्याय च नमः काट्याय च गवरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृभ्यो धनुकृभ्यशवो नमो नमो वः किरीकेभ्यो देवानागुरुदेभ्यो नमो विचिन्वत्केभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अंधसस्पदे दरिद्रनीललोहित आसां प्रजानामेकां पशूनां भेर्मानुरोगमोचनः किञ्चन ममता इमा रुद्राय तवसे कपदिने क्षयद्वीराय प्रभरामहे मतिः जता समसद्विपदे चतुर्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवा रुद्रस्य भेखजी तया नो मिडजीवसे परिणो रुद्रस्य हेतिर्विणक्तु परित्वे कस्य दुर्मतिरगायो अवस्थिरा मघवद्वस्तनुकमेढ्वस्तोकाय तनयाय मृदामे दुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृतिं वसान आचर पिनाकं बिभ्रदा गहि विकृत विलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहे तयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां ते कागुसहस्रयोजने वधन्वानि तन्मसि अस्मिन् मात्यर्णवे तरिक्षे भवा अधिते कागुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठादिवगुं रुद्रा उपसिताः ते कागुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठाः सर्वा अधः क्षमाचराः ते कागुसहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुशग्विञ्जरा नीलग्रीवा विलोहिताः ते कागुसहस्रयोजने वधन्वानि तन्मसि जे भूतानां
मधिपतयो विशिखासाः कपर्दिनः ते कागुंसहस्रयोजने वधन्वानि तन्मसि जय पदां पतिरक्षय ऐलवृदा आयुर्जुधाः ते कागुंसहस्रयोजने वधन्वानि तन्मसि जय तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः ते कागुंसहस्रयोजने वधन्वानि तन्मसि जैने कुविदन्ति पात्रे कुपिबतो जनान्न ते कागुंसहस्रयोजने वधन्वानि तन्मसि जये तावन्तस्य भूयागुंसस्य दिशो रुद्राभितस्थिरे ते कागुंसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जय दिवि जय काम्बरिकमिकवा तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर्दशोधीचीर् दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्मो जशनो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जय काम्वातैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्मो जशनो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय घामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्मो जशनो द्वेष्टितमेघाञ्जं मे दद्मः हरिः ॐ मा वयगुं सोमव्रते तव मनस्तनु कुविव्रतः प्रजावन्तः सचे महि एकते रुद्रभागः सस्वस्राम्बिकया तञ्जुकसुस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमधीमहजवदेवन्त्यम्बकं जथानो वस्य संस्कर्द्यथानः श्रेयसस्कर्द्यथानो व्यवसाय याता भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजं मा सुखं मेघाय मेघ्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मुजवतोतिः अवततं मा जदेवे कुत्रायुखं तन्नो अस्तुत्रायुखं मा शिवो नामास्वधितिष्ठे पिता नमस्ते अस्तु माहि गुंसेः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ मा उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासवाश्चाभियुगवाच विक्षिपः स्वाहा अग्निगुं हृदयेन शनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जग्ना सर्वं मतस्नाभ्यामीशानं मन्यु